ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन प्रतिदाकरणपुराणमणिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीं मम्मत्वाखिलशं ददामि भगवद्गीतिर्भवेद्वासिनीम् नमस्तुते व्यासविशालबुद्धये पुल्लारवृन्दाय तपत्रन्यत्र येन त्वया भारततैलपूर्णं प्रचालितं ज्ञानमहं प्रदीप प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्रा कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणजटाजयतबला गान्धारनीलोत्पला शल्यद्रोणवती कृपेणमरलीकर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकना दुर्योधना भर्तिनी श्रोत्रिणा खलु पाण्डवैरणनिधि कैवर्तकं केशव पाराशर्यवतः सरोजममलं गीतार्थज्ञानोदकं नानाख्यानककेसरं शर्मदा हरिकथा सम्बोधना बोधितां लोके सज्जनसल्पदैराप्यपीयमानं मुदा भूयद भारतपङ्कजं कलिमले कलिमलप्रध्वंसने श्रेयसे मुखं करोति वाचालं पङ्गुलं गयते गुरं यत्कृपातमहं वन्दे परमानन्दमाधवम् शान्ताकारं भुजशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिवीर्ध्यानगम्यं वन्दे विष्णुभवरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्यन्तु दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्त्यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्त्यं योगिनो यस्यान्तन्नविदो सुरासुरगणा देवाय तस्मै नमः खर्वस्थूलतलं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रसन्नं मणिखण्डलाब्जवदनं व्यालोलगन्धस्थलं दन्ताघालविदारितारिविनयः सिन्दूरशोभाकरं वन्दे शैलसुताश्रुतं गणपतिं सिद्धिप्रदं कामदं देयः सदा सवितृमण्डलमध्यवर्ति नारायणे शिरसः सरसन्नभीष्टः केयूरमन्मकुरकुण्डलमां किरीटी हरिणमुभूयत् तीर्थशङ्खचक्रम् या माया मधुकैटभः प्रमथिनी या मायि सन्मूलिनी या दुम्रे क्षणदण्डमण्डमथनी या रक्तबीजासिनी शक्ति शुम्भनिशुम्भदैत्यतरिणी या सिद्धिलक्ष्मी परा सा दुर्गा न कोटिशक्तिसहिता मां पातु विश्वेश्वरी ओम् वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कालं वन्दे पण्डगभूषणं मृगवदा वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कमणिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् आदौ रामतपोवनादिगानं हत्वा मृगं काञ्चनं वैदेह्यलं जटायुतलं सुग्रीवसिंहासनं बालीनिर्धनं समुद्रतलं लङ्कापुरीदानं पश्चाद्रावणकुम्भकर्णनं एतद्धि रामायणम् आदौ देवकी देवगर्भधरणी गोपीगृहवर्धनं मायापूतनजीवितापहरणं गोवर्धनोदाहरणम् कंसच्छेदनकौरवादिहरणं कुन्तीसुतापालनम् एतद् भागवतं पुराणकल्पं श्रीकृष्णलीलामृतम् ओम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् सत्कल्कलमण्डिकानां माला तृप्तासनस्ता स्फटिकमणिनिवै मण्डितैः मण्डिताङ्गैः शुभ्रैरुग्रैररद्भ्रैरुपरिव्यस्तैः मुक्तिपीयूषभासैः रानन्दीनः पुनीयादरिनकदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिव्यदसुरनलश्चन्द्रसूर्यौ च न्यस्रे कला भाषा शिरोदः पठितमृता मन्त्रमुग्धा सुभासम् अन्तस्थं यस्य विश्वं सुरनरखागो भोगिगन्धर्वदैतस् चित्रं रम्यते शं त्रिभुवनभवशं विश्वमेशं नमामि मेघश्यामं पीतकौशेयवासं
शिवसाङ्गं कौस्तुभोद्भाषिताङ्गं पुण्योपेता पुण्डरीकायताक्षं विष्णुर्वन्दे सर्वलोकैकनाथम्।